अथ एकाक्षर गणपति कवचम्। श्री गणेशाय नमः। नमस्तस्मै गणेशाय सर्वविघ्न विनाशिने कार्यारंभेषु सर्वेषु पूजितो यः सुरैरपि। पार्वती उवाच भगवन् देवदेवेश लोकानुग्रहकारकः इदानीं श्रोत्रीमिच्छामि कवचं यत् प्रकाशितम् एकाक्षरस्य मन्त्रस्य त्वया प्रीतेन चेतसा वदैतद्विधिवद् देव यदि ते वल्लभास्यहम्। ईश्वर उवाच शृणु देवी प्रवक्ष्यामि नाख्ये मयपि ते ध्रुवम् एकाक्षरस्य मन्त्रस्य कवचं सर्वकामदाम् यस्य स्मरणमान्त्रेण न विघ्नाः प्रभवन्ति। त्रिकालम् एकालं वा ये पठन्ति सदा नराः तेषां क्वापि भयं नास्ति संग्रामे संकटे गिरौ। भूतवेतालरक्षोभिर्ग्रहश्चापि न बाध्यते इदं कवचं ज्ञात्वा यो जपेत गणनायकम् न च सिद्धिमाप्नोति मूढो वर्षशतैरपि। अघोरो मे यथा मन्त्रो मन्त्राणामुत्तमोत्तमाः तथेदं कवचं देवी दुर्लभं भुवि मानवैः। गोपनीयं प्रयत्नेन नाञ्जयेयं यस्य कस्यचित् तव प्रीतया महेशानि कवचं कथ्येद्भुतम् एकाक्षरस्य मन्त्रस्य गणकश्चरशरीरितः त्रिष्टुपः छन्दस्तु विघ्नेशो देवता परिकीर्तिता। गम्भीजं शक्तिरोङ्कारः सर्वकामार्थसिद्धये सर्वविघ्नविनाशाय विनियोगस्तु कीर्तितः। गणेशो मे शिरः पातु भालं पातु गजाननः नेत्रे गणपतिः पातु गजकर्णः श्रुति मम। कपोलो गणनाथस्तु घ्राणं गन्धर्वपूजितः मुखं मे सुमुखः पातु चिबुकं गिरिजासुतः। जिह्वां पातु गणक्रीडो दन्तान् रक्षतु दुर्मुखः। वाचं विनायकः पातु कष्टं पातु महोत्कटः। स्कन्धौ पातु गज स्कन्धौ बाहु मे विघ्ननाशनः। हस्तौ रक्षतु हेरम्बो वक्षः पातु महाबलः। हृदयं मे गणपति रुद्रं मे महोदरः। नाभिः गम्भीरहृदयः पृष्ठं पातु शूरप्रियः। कटिं मे विकटः पातु गुह्यं मे गुहपूजितः। उरु मे पातु कौमारं जानुनी च गणाधिपः। जङ्घे गजप्रदः पातु गुल्फौ मे धूर्जटिप्रियः। चरणौ दुर्जयः पातुर्साङ्गं गणनायकः। आमोदौ मे ग्रतः पातु प्रमोदः पातु पृष्ठतः। दक्षिणे पातु सिद्धीशो वामे विघ्नधरार्चितः। प्राच्यां रक्षतु मां नेत्यं चिन्तामणि विनायकः। आग्नेयां वक्रतुण्डो मे दक्षिणस्यामुमाशुतः। नैऋत्यां सर्वविघ्नेशः पातु नित्यं गणेश्वरः। पृथिव्यां सिद्धिदः पातु वायव्यां गजकर्णकः। कौबेर्यां सर्वसिद्धिसः ईशान्यामीशनन्दनः। ऊर्ध्वं विनायकः पातु अधो मूषकवाहनः। दिवागो क्षीरधवलः पातु नित्यं गजाननः। रात्रौ पातु गणक्रीडाः सन्धयोः सुरवन्दिताः। पाशाङ्कुशाभयकरः सर्वत्र पातु मां सदा। ग्रहभूतपिशाचेभ्यः पातु नित्यं गजाननः। स्वत्वं राजस्तमो वाचं बुद्धिं ज्ञानं स्मृतिं दयां। धर्मचतुर्विधं लक्ष्मीं लज्जां कीर्तिं कुलं वपुः।
धनं धान्यं गृहं दारान् पौत्रान् सखींस्तथा एकदन्तोऽवतु श्रीमान् सर्वतः शङ्करात्मजा सिद्धिदं कीर्तिदं देवी त्रिपठे नियतः शुचिः एककालं द्विकालं वापि भक्तिमान् न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु विद्यते सर्वपापविनिर्मुक्तो जायते भुवि मानवाः यं यं कामयते नित्यं सुदुर्लभमनोरथां तं तं प्राप्नोति सकलं षड्मासानात्र संशयः मोहनस्तम्भनाकर्ष मारणो च चाटनं वशाम् स्मरणादेव जायन्ते नात्र कार्या विचारणा सर्वविघ्नहरं देवं गृहपीडानिवारणं सर्वशत्रुक्षयकरं सर्वापत्तिनिवारणं धृतवेदं कवचं देवी यो जपेन मन्त्रमुत्तमं न वाच्यते सविघ्नौघैः कदाचिदपि कुत्रचित् भूर्जे लिखित्वा विधिवत् धारयेद्यो नरः शुचिः एकबाहो शिरः कण्ठे पूजयित्वा गणाधिपाम् एकाक्षरस्य मन्त्रस्य कवचं देवि दुर्लभं यो धारयेन महेशानि न विघ्नैरभिभूयते गणेश हृदयं नाम कवचं सर्वसिद्धिदं पठेद् वा पाठयेद् वापि तस्य सिद्धिकरे स्थिता न प्रकाश्यं महेशानि कवचं यत्र कुत्रचित् दातव्यं भक्तियुक्ताय गुरुदेवपराय च नमस्तस्मै गणेशाय सर्वविघ्नविनाशिने कार्यारम्भेषु सर्वेषु पूजितो यः सुरैरपि पार्वती उवाच भगवन् देवदेवेश लोकानुग्रहकारकः इदानीं श्रोत्रीमिच्छामि कवचं यत् प्रकाशिताम् एकाक्षरस्य मन्त्रस्य त्वया प्रीतेन चेतसा वदैतद्विधिवद् देव यदि ते वल्लभास्यहम् ईश्वर उवाच शृणु देवी प्रवक्ष्यामि नाख्ये मयपि ते ध्रुवम् एकाक्षरस्य मन्त्रस्य कवचं सर्वकामदां यस्य स्मरणमान्त्रेण न विघ्नाः प्रभवन्ति त्रिकालम् एकालं वा ये पठन्ति सदा नराः तेषां क्वापि भयं नास्ति संग्रामे संकटे गिरौ भूतवेतालरक्षोभिर्ग्रहश्चापि न बाध्यते इदं कवचं ज्ञात्वा यो जपेत गणनायकाम् न च सिद्धिमाप्नोति मूढो वर्षशतैरपि अघोरो मे यथा मन्त्रो मन्त्राणामुत्तमोत्तमाः तथेदं कवचं देवी दुर्लभं भुवि मानवैः गोपनीयं प्रयत्नेन नाञ्जयेयं यस्य कस्यचित् तव प्रीतया महेशानि कवचं कथ्येद्भुताम् एकाक्षरस्य मन्त्रस्य गणकश्चरशिरीरितः त्रिष्टुपः छन्दस्तु विघ्नेशो देवता परिकीर्तिता गम्बीजं शक्तिरोङ्कारः सर्वकामार्थसिद्धये सर्वविघ्नविनाशाय विनियोगस्तु कीर्तितः गणेशो मे शिरः पातु भालं पातु गजाननः नेत्रे गणपतिः पातु गजकर्णः श्रुति मम कपोलो गणनाथस्तु घ्राणं गन्धर्वपूजितः मुखं मे सुमुखः पातु चिबुकं गिरिजासुतः जिह्वां पातु गणक्रीडो दन्तान् रक्षतु दुर्मुखः वाचं विनायकः पातु कष्टं पातु महोत्कटः स्कन्धौ पातु गज स्कन्धौ बाहु मे विघ्ननाशनः हस्तौ रक्षतु हेरम्बो वक्षः पातु महाबलः हृदयं मे गणपति रुद्रं मे महोदरः नाभिः गम्भीरहृदयः पृष्ठं पातु शूरप्रियः कटिं मे विकटः पातु
गुह्यं मे गुहपूजितः उरु मे पातु कौमारं जानुनी च गणाधिपः जङ्घे गजप्रदः पातु गुल्फौ मे धूर्जटिप्रियः चरणौ दुर्जयः पातुर्साङ्गं गणनायकः आमोदौ मे ग्रतः पातु प्रमोदः पातु पृष्ठतः दक्षिणे पातु सिद्धीशो वामे विघ्नधरार्चितः प्राच्यां रक्षतु मां नित्यं चिन्तामणिविनायकः आग्नेयां वक्रतुण्डो मे दक्षिणस्यामुमाशुतः नैऋत्यां सर्वविघ्नेशः पातु नित्यं गणेश्वरः प्रतीक्यां सिद्धिदः पातु वायव्यां गजकर्णकः कौबेर्यां सर्वसिद्धिसः ईशान्यामीशनन्दनः ऊर्ध्वं विनायकः पातु अधो मूषकवाहनः दिवागो क्षीरधवलः पातु नित्यं गजाननः रात्रौ पातु गणक्रीडाः सन्धयोः सुरवन्दिताः पाशाङ्कुशाभयकरः सर्वत्र पातु मां सदा ग्रहभूतपिशाचेभ्यः पातु नित्यं गजाननः स्वत्वं राजस्तमो वाचं बुद्धिं ज्ञानं स्मृतिं दयां धर्मचतुर्विधं लक्ष्मीं लज्जां कीर्तिं कुलं वपुः धनं धान्यं गृहं दारान् पौत्रान् सखीस्तथा एकदन्तोऽवतु श्रीमान् सर्वतः शङ्करात्मजः सिद्धिदं कीर्तिदं देवी त्रिपठे नियतः शुचिः एककालं द्विकालं वापि भक्तिमान् न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु विद्यते सर्वपापविनिर्मुक्तो जायते भुवि मानवः यं यं कामयते नित्यं सुदुर्लभमनोरथां तं तं प्राप्नोति सकलं षड्मासानात्र संशयः मोहनस्तम्भनाकर्ष मारणो च चाटनं वशां स्मरणादेव जायन्ते नात्र कार्या विचारणा सर्वविघ्नहरं देवं गृहपीडानिवारणं सर्वशत्रुक्षयकरं सर्वापत्तिनिवारणं धृतवेदं कवचं देवी यो जपेन मन्त्रमुत्तमं न वाच्यते सविघ्नौघैः कदाचिदपि कुत्रचित् भूर्जे लिखित्वा विधिवत् धारयेद्यो नरः शुचिः एकबाहो शिरः कण्ठे पूजयित्वा गणाधिपम् एकाक्षरस्य मन्त्रस्य कवचं देवि दुर्लभं यो धारयेन महेशानि न विघ्नैरभिभूयते गणेशहृदयं नाम कवचं सर्वसिद्धिदं पठेद् वा पाठयेद् वापि तस्य सिद्धिकरे स्थिता न प्रकाश्यं महेशानि कवचं यत्र कुत्रचित् दातव्यं भक्तियुक्ताय गुरुदेवपराय च नमस्तस्मै गणेशाय सर्वविघ्नविनाशिने कार्यारम्भेषु सर्वेषु पूजितो यः सुरैरपि पार्वती उवाच भगवन् देवदेवेश लोकानुग्रहकारकः इदानीं श्रोत्रीमिच्छामि कवचं यत् प्रकाशितम् एकाक्षरस्य मन्त्रस्य त्वया प्रीतेन चेतसा वदैतद्विधिवद् देव यदि ते वल्लभास्यहम् ईश्वर उवाच शृणु देवी प्रवक्ष्यामि नाख्ये मयपि ते ध्रुवम् एकाक्षरस्य मन्त्रस्य कवचं सर्वकामदां यस्य स्मरणमान्त्रेण न विघ्नाः प्रभवन्ति त्रिकालम् एकालं वा ये पठन्ति सदा नराः तेषां क्वापि भयं नास्ति संग्रामे संकटे गिरौ भूतवेतालरक्षोभिर्ग्रहश्चापि न बाध्यते इदं कवचं ज्ञात्वा यो जपेत गणनायकं न च सिद्धिमाप्नोति मूढो वर्षशतैरपि अघोरो मे यथा मन्त्रो
मन्त्राणामुत्तमोत्तमाः तथेदं कवचं देवी दुर्लभं भुवि मानवैः गोपनीयं प्रयत्नेन नाञ्जयेयं यस्य कस्यचित् तव प्रीतया महेशानि कवचं कथ्येद्भुतम् एकाक्षरस्य मन्त्रस्य गणकश्चरशरीरितः त्रिष्टुपः छन्दस्तु विघ्नेशो देवता परिकीर्तिता गम्बीजं शक्तिरोङ्कारः सर्वकामार्थसिद्धये सर्वविघ्नविनाशाय विनियोगस्तु कीर्तितः गणेशो मे शिरः पातु भालं पातु गजाननः नेत्रे गणपतिः पातु गजकर्णः श्रुति मम कपोलो गणनाथस्तु घ्राणं गन्धर्वपूजितः मुखं मे सुमुखः पातु चिबुकं गिरिजासुतः जिह्वां पातु गणक्रीडो दन्तान् रक्षतु दुर्मुखः वाचं विनायकः पातु कष्टं पातु महोत्कटः स्कन्धौ पातु गज स्कन्धौ बाहु मे विघ्ननाशनः हस्तौ रक्षतु हेरम्बो वक्षः पातु महाबलः हृदयं मे गणपति रुद्रं मे महोदरः नाभिः गम्भीरहृदयः पृष्ठं पातु शूरप्रियः कटिं मे विकटः पातु गुह्यं मे गुहपूजितः उरु मे पातु कौमारं जानुनी च गणाधिपः जङ्घे गजप्रदः पातु गुल्फौ मे धूर्जटिप्रियः चरणौ दुर्जयः पातुर्साङ्गं गणनायकः आमोदौ मे ग्रतः पातु प्रमोदः पातु पृष्ठतः दक्षिणे पातु सिद्धीशो वामे विघ्नधरार्चितः प्राच्यां रक्षतु मां नेत्यं चिन्तामणि विनायकः आग्नेयां वक्रतुण्डो मे दक्षिणस्यामुमाशुतः नैऋत्यां सर्वविघ्नेशः पातु नित्यं गणेश्वरः पृथिव्यां सिद्धिदः पातु वायव्यां गजकर्णकः कौबेर्यां सर्वसिद्धिसः ईशान्यामीशनन्दनः ऊर्ध्वं विनायकः पातु अधो मूषकवाहनः दिवागो क्षीरधवलः पातु नित्यं गजाननः रात्रौ पातु गणक्रीडाः सन्धयोः सुरवन्दिताः पाशाङ्कुशाभयकरः सर्वत्र पातु मां सदा ग्रहभूतपिशाचेभ्यः पातु नित्यं गजाननः स्वत्वं राजस्तमो वाचं बुद्धिं ज्ञानं स्मृतिं दयां धर्मचतुर्विधं लक्ष्मीं लज्जां कीर्तिं कुलं वपुः धनं धान्यं गृहं दारान् पौत्रान् सखीस्तथा एकदन्तो वतु श्रीमान् सर्वतः शङ्करात्मजः सिद्धिदं कीर्तिदं देवी त्रिपठे नियतः शुचिः एककालं द्विकालं वापि भक्तिमान् न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु विद्यते सर्वपापविनिर्मुक्तो जायते भुवि मानवः यं यं कामयते नित्यं सुदुर्लभमनोरथं तं तं प्राप्नोति सकलं षड्मासानात्र संशयः मोहनस्तम्भनाकर्ष मारणो च चाटनं वशां स्मरणादेव जायन्ते नात्र कार्या विचारणा सर्वविघ्नहरं देवं ग्रहपीडानिवारणं सर्वशत्रुक्षयकरं सर्वापत्तिनिवारणं धृतवेदं कवचं देवी यो जपेन मन्त्रमुत्तमं न वाच्यते सविघ्नौघैः कदाचिदपि कुत्रचित् भूर्जे लिखित्वा विधिवत् धारयेद्यो नरः शुचिः एकबाहो शिरः कण्ठे पूजयित्वा गणाधिपम् एकाक्षरस्य मन्त्रस्य कवचं देवी दुर्लभं यो धारयेन महेशानि न विघ्नैरभिभूयते गणेश हृदयं नाम कवचं सर्वसिद्धिदं पठेद् वा पाठयेद् वापि
तस्य सिद्धिकरे स्थिता न प्रकाश्यं महेशानि कवचं यत्र कुत्र चेत् दातव्यं भक्तियुक्ताय गुरुदेवपराय च। नमस्तस्मै गणेशाय सर्वविघ्नविनाशिने कार्यारम्भेषु सर्वेषु पूजितो यः सुरैरपि। पार्वती उवाच भगवन् देवदेवेश लोकानुग्रहकारकः इदानीं श्रोत्रीमिच्छामि कवचं यत् प्रकाशितम् एकाक्षरस्य मन्त्रस्य त्वया प्रीतेन चेतसा वदैतद्विधिवद्देव यदि ते वल्लभास्यहम्। ईश्वर उवाच शृणु देवी प्रवक्ष्यामि नाख्ये मयपि ते ध्रुवम् एकाक्षरस्य मन्त्रस्य कवचं सर्वकामदाम् यस्य स्मरणमात्रेण न विघ्नाः प्रभवन्ति त्रिकालम् एकालं वा ये पठन्ति सदा नराः तेषां क्वापि भयं नास्ति संग्रामे संकटे गिरौ भूतवेतालरक्षोभिर्ग्रहश्चापि न बाध्यते इदं कवचं ज्ञात्वा यो जपेत गणनायकम् न च सिद्धिमाप्नोति मूढो वर्षशतैरपि। अघोरो मे यथा मन्त्रो मन्त्राणामुत्तमोत्तमाः तथेदं कवचं देवी दुर्लभं भुवि मानवैः गोपनीयं प्रयत्नेन नाञ्जयेयं यस्य कस्यचित् तव प्रीतया महेशानि कवचं कथ्येद्भुतम् एकाक्षरस्य मन्त्रस्य गणकश्चरशरीरितः त्रिष्टुपः छन्दस्तु विघ्नेशो देवता परिकीर्तिता गम्भीजं शक्तिरोङ्कारः सर्वकामार्थसिद्धये सर्वविघ्नविनाशाय विनियोगस्तु कीर्तितः। गणेशो मे शिरः पातु भालं पातु गजाननः नेत्रे गणपतिः पातु गजकर्णः श्रुति मम कपोलो गणनाथस्तु घ्राणं गन्धर्वपूजितः मुखं मे सुमुखः पातु चिबुकं गिरिजासुतः जिह्वां पातु गणक्रीडो दन्तान् रक्षतु दुर्मुखः वाचं विनायकः पातु कष्टं पातु महोत्कटः स्कन्धौ पातु गज स्कन्धौ बाहु मे विघ्ननाशनः हस्तौ रक्षतु हेरम्बो वक्षः पातु महाबलः हृदयं मे गणपति रुद्रं मे महोदरः नाभिः गम्भीरहृदयः पृष्ठं पातु शूरप्रियः कटिं मे विकटः पातु गुह्यं मे गुहपूजितः उरु मे पातु कौमारं जानुनी च गणाधिपः जङ्घे गजप्रदः पातु गुल्फौ मे धूर्जटिप्रियः चरणौ दुर्जयः पातुर्साङ्गं गणनायकः आमोदौ मे ग्रतः पातु प्रमोदः पातु पृष्ठतः दक्षिणे पातु सिद्धीशो वामे विघ्नधरार्चितः प्राच्यां रक्षतु मां नेत्यां चिन्तामणिविनायकः आग्नेयां वक्रतुण्डो मे दक्षिणस्यामुमाशुतः नैऋत्यां सर्वविघ्नेशः पातु नित्यं गणेश्वरः प्रतीक्यां सिद्धिदः पातु वायव्यां गजकर्णकः कौबेर्यां सर्वसिद्धिसः ईशान्यामीशनन्दनः ऊर्ध्वं विनायकः पातु अधो मूषकवाहनः दिवागो क्षीरधवलः पातु नित्यं गजाननः रात्रौ पातु गणक्रीडाः सन्धयोः सुरवन्दिताः पाशाङ्कुशाभयकरः सर्वत्र पातु मां सदा ग्रहभूतपिशाचेभ्यः पातु नित्यं गजाननः स्वत्वं राजस्तमो वाचं बुद्धिं ज्ञानं स्मृतिं दयां धर्मचतुर्विधं लक्ष्मीं लज्जां कीर्तिं कुलं वपुः धनं धान्यं गृहं दारान्
पौत्रान् सखींस्तथा एकदन्तोऽवतु श्रीमान् सर्वतः शङ्करात्मजाः सिद्धिदं कीर्तिदं देवी त्रिपठे नियतः शुचिः एककालं द्विकालं वापि भक्तिमान् न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु विद्यते सर्वपापविनिर्मुक्तो जायते भुवि मानवाः यं यं कामयते नित्यं सुदुर्लभमनोरथां तं तं प्राप्नोति सकलं षड्मासानात्र संशयः मोहनस्तम्भनाकर्ष मारणो च चाटनं वशाम् स्मरणादेव जायन्ते नात्र कार्या विचारणा सर्वविघ्नहरं देवं गृहपीडानिवारणं सर्वशत्रुक्षयकरं सर्वापत्तिनिवारणं धृतवेदं कवचं देवी यो जपेन मन्त्रमुत्तमं न वाच्यते सविघ्नौघैः कदाचिदपि कुत्रचित् भूर्जे लिखित्वा विधिवत् धारयेद्यो नरः शुचिः एकबाहो शिरः कंठे पूजयित्वा गणाधिपाम् एकाक्षरस्य मन्त्रस्य कवचं देवी दुर्लभं यो धारयेन महेशानि न विघ्नैरभिभूयते गणेश हृदयं नाम कवचं सर्वसिद्धिदं पठेद् वा पाठयेद् वापि तस्य सिद्धिकरे स्थिता न प्रकाश्यं महेशानि कवचं यत्र कुत्रचित् दातव्यं भक्तियुक्ताय गुरुदेवपराय च नमस्तस्मै गणेशाय सर्वविघ्नविनाशिने कार्यारम्भेषु सर्वेषु पूजितो यः सुरैरपि पार्वती उवाच भगवन् देवदेवेश लोकानुग्रहकारकः इदानीं श्रोत्रीमिच्छामि कवचं यत् प्रकाशिताम् एकाक्षरस्य मन्त्रस्य त्वया प्रीतेन चेतसा वदैतद्विधिवद् देव यदि ते वल्लभास्यहम् ईश्वर उवाच शृणु देवी प्रवक्ष्यामि नाख्ये मयपि ते ध्रुवम् एकाक्षरस्य मन्त्रस्य कवचं सर्वकामदाम् यस्य स्मरणमान्त्रेण न विघ्नाः प्रभवन्ति त्रिकालम् एकालं वा ये पठन्ति सदा नराः तेषां क्वापि भयं नास्ति संग्रामे संकटे गिरौ भूतवेतालरक्षोभिर्ग्रहश्चापि न बाध्यते इदं कवचं ज्ञात्वा यो जपेत गणनायकां न च सिद्धिमाप्नोति मूढो वर्षशतैरपि अघोरो मे यथा मन्त्रो मन्त्राणामुत्तमोत्तमाः तथेदं कवचं देवी दुर्लभं भुवि मानवैः गोपनीयं प्रयत्नेन नाञ्जयेयं यस्य कस्यचित् तव प्रीतया महेशानि कवचं कथ्येद्भुताम् एकाक्षरस्य मन्त्रस्य गणकश्चरशरीरितः त्रिष्टुपः छन्दस्तु विघ्नेशो देवता परिकीर्तिता गम्भीजं शक्तिरोङ्कारः सर्वकामार्थसिद्धये सर्वविघ्नविनाशाय विनियोगस्तु कीर्तितः गणेशो मे शिरः पातु भालं पातु गजाननः नेत्रे गणपतिः पातु गजकर्णः श्रुति मम कपोलो गणनाथस्तु घ्राणं गन्धर्वपूजितः मुखं मे सुमुखः पातु चिबुकं गिरिजासुतः जिह्वां पातु गणक्रीडो दन्तान् रक्षतु दुर्मुखः वाचं विनायकः पातु कष्टं पातु महोत्कटः स्कन्धौ पातु गज स्कन्धौ बाहु मे विघ्ननाशनः हस्तौ रक्षतु हेरम्बो वक्षः पातु महाबलः हृदयं मे गणपति रुद्रं मे महोदरः नाभिः गम्भीरहृदयः पृष्ठं पातु शूरप्रियः कटिं मे विकटः पातु गुह्यं मे गुहपूजितः उरु मे पातु कौमारं
जानुनी च गणाधिपः जङ्घे गजप्रदः पातु गुल्फौ मे धूर्जटिप्रियः चरणौ दुर्जयः पातुर्साङ्गं गणनायकः आमोदौ मे ग्रतः पातु प्रमोदः पातु पृष्ठतः दक्षिणे पातु सिद्धीशो वामे विघ्नधरार्चितः प्राच्याम रक्षतु मां नित्यं चिन्तामणिविनायकः आग्नेयाम वक्रतुण्डो मे दक्षिणस्यामुमाशुतः नैऋत्याम सर्वविघ्नेशः पातु नित्यं गणेश्वरः पृथिव्याम सिद्धिदः पातु वायव्याम गजकर्णकः कौबेर्याम सर्वसिद्धिसः ईशान्यामीशनन्दनः ऊर्ध्वं विनायकः पातु अधो मूषकवाहनः दिवागो क्षीरधवलः पातु नित्यं गजाननः रात्रौ पातु गणक्रीडाः सन्धयोः सुरवन्दिताः पाशाङ्कुशाभयकरः सर्वत्र पातु मां सदा ग्रहभूतपिशाचेभ्यः पातु नित्यं गजाननः स्वत्वं राजस्तमो वाचं बुद्धिं ज्ञानं स्मृतिं दयां धर्मचतुर्विधं लक्ष्मीं लज्जां कीर्तिं कुलं वपुः धनं धान्यं गृहं दारान् पौत्रान् सखीस्तथा एकदन्तो वतु श्रीमान् सर्वतः शङ्करात्मजा सिद्धिदं कीर्तिदं देवी त्रिपठे नियतः शुचिः एककालं द्विकालं वापि भक्तिमान् न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु विद्यते सर्वपापविनिर्मुक्तो जायते भुवि मानवः यं यं कामयते नित्यं सुदुर्लभमनोरथं तं तं प्राप्नोति सकलं षड्मासानात्र संशयः मोहनस्तम्भनाकर्ष मारणो च चाटनं वशां स्मरणादेव जायन्ते नात्र कार्या विचारणा सर्वविघ्नहरं देवं गृहपीडानिवारणं सर्वशत्रुक्षयकरं सर्वापत्तिनिवारणं धृतवेदं कवचं देवी यो जपेन मन्त्रमुत्तमं न वाच्यते सविघ्नौघैः कदाचिदपि कुत्रचित् भूर्जे लिखित्वा विधिवत् धारयेद्यो नरः शुचिः एकबाहो शिरः कण्ठे पूजयित्वा गणाधिपम् एकाक्षरस्य मन्त्रस्य कवचं देवि दुर्लभं यो धारयेन महेशानि न विघ्नैरभिभूयते गणेश हृदयं नाम कवचं सर्वसिद्धिदं पठेद वा पाठयेद वापि तस्य सिद्धिः करे स्थिता न प्रकाश्यं महेशानि कवचं यत्र कुत्रचित् दातव्यं भक्तियुक्ताय गुरुदेवपराय च नमस्तस्मै गणेशाय सर्वविघ्नविनाशिने कार्यारम्भेषु सर्वेषु पूजितो यः सुरैरपि पार्वती उवाच भगवन् देवदेवेश लोकानुग्रहकारकः इदानीं श्रोत्रीमिच्छामि कवचं यत् प्रकाशितम् एकाक्षरस्य मन्त्रस्य त्वया प्रीतेन चेतसा वदैतद्विधिवद् देव यदि ते वल्लभास्यहम् ईश्वर उवाच शृणु देवी प्रवक्ष्यामि नाख्ये मयपि ते ध्रुवम् एकाक्षरस्य मन्त्रस्य कवचं सर्वकामदां यस्य स्मरणमान्त्रेण न विघ्नाः प्रभवन्ति त्रिकालम् एकालं वा ये पठन्ति सदा नराः तेषां क्वापि भयं नास्ति संग्रामे संकटे गिरौ भूतवेतालरक्षोभिर्ग्रहश्चापि न बाध्यते इदं कवचं ज्ञात्वा यो जपेत गणनायकम् न च सिद्धिमाप्नोति मूढो वर्षशतैरपि अघोरो मे यथा मन्त्रो मन्त्राणामुत्तमोत्तमाः तथेदं कवचं देवी
दुर्लभं भुवि मानवैः गोपनीयं प्रयत्नेन नाञ्जयेयं यस्य कस्यचित् तव प्रीतया महेशानि कवचं कथ्येद्भुतम् एकाक्षरस्य मन्त्रस्य गणकश्चरशिरीरितः त्रिष्टुपः छन्दस्तु विघ्नेशो देवता परिकीर्तिता गम्भीजं शक्तिरोङ्कारः सर्वकामार्थसिद्धये सर्वविघ्नविनाशाय विनियोगस्तु कीर्तितः गणेशो मे शिरः पातु भालं पातु गजाननः नेत्रे गणपतिः पातु गजकर्णः श्रुति मम कपोलो गणनाथस्तु घ्राणं गन्धर्वपूजितः मुखं मे सुमुखः पातु चिबुकं गिरिजासुतः जिह्वां पातु गणक्रीडो दन्तान् रक्षतु दुर्मुखः वाचं विनायकः पातु कष्टं पातु महोत्कटः स्कन्धौ पातु गज स्कन्धौ बाहु मे विघ्ननाशनः हस्तौ रक्षतु हेरम्बो वक्षः पातु महाबलः हृदयं मे गणपति रुद्रं मे महोदरः नाभिः गम्भीरहृदयः पृष्ठं पातु शूरप्रियः कटिं मे विकटः पातु गुह्यं मे गुहपूजितः उरु मे पातु कौमारं जानुनी च गणाधिपः जङ्घे गजप्रदः पातु गुल्फौ मे धूर्जटिप्रियः चरणौ दुर्जयः पातुर्साङ्गं गणनायकः आमोदौ मे ग्रतः पातु प्रमोदः पातु पृष्ठतः दक्षिणे पातु सिद्धीशो वामे विघ्नधरार्चितः प्राच्यां रक्षतु मां नेत्यं चिन्तामणि विनायकः आग्नेयां वक्रतुण्डो मे दक्षिणस्यामुमाशुतः नैऋत्यां सर्वविघ्नेशः पातु नित्यं गणेश्वरः प्रतीक्यां सिद्धिदः पातु वायव्यां गजकर्णकः कौबेर्यां सर्वसिद्धिसः ईशान्यामीशनन्दनः ऊर्ध्वं विनायकः पातु अधो मूषकवाहनः दिवागो क्षीरधवलः पातु नित्यं गजाननः रात्रौ पातु गणक्रीडाः सन्धयोः सुरवन्दिताः पाशाङ्कुशाभयकरः सर्वत्र पातु मां सदा ग्रहभूतपिशाचेभ्यः पातु नित्यं गजाननः स्वत्वं राजस्तमो वाचं बुद्धिं ज्ञानं स्मृतिं दयां धर्मचतुर्विधं लक्ष्मीं लज्जां कीर्तिं कुलं वपुः धनं धान्यं गृहं दारान् पौत्रान् सखीस्तथा एकदन्तो वतु श्रीमान् सर्वतः शङ्करात्मजः सिद्धिदं कीर्तिदं देवी त्रिपठे नियतः शुचिः एककालं द्विकालं वापि भक्तिमान् न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु विद्यते सर्वपापविनिर्मुक्तो जायते भुवि मानवः यं यं कामयते नित्यं सुदुर्लभमनोरथं तं तं प्राप्नोति सकलं षड्मासानात्र संशयः मोहनस्तम्भनाकर्ष मारणो च चाटनं वशां स्मरणादेव जायन्ते नात्र कार्या विचारणा सर्वविघ्नहरं देवं गृहपीडानिवारणं सर्वशत्रुक्षयकरं सर्वापत्तिनिवारणं धृतवेदं कवचं देवी यो जपेन मन्त्रमुत्तमं न वाच्यते सविघ्नौघैः कदाचिदपि कुत्रचित् भूर्जे लिखित्वा विधिवत् धारयेद्यो नरः शुचिः एकबाहो शिरः कण्ठे पूजयित्वा गणाधिपम् एकाक्षरस्य मन्त्रस्य कवचं देवि दुर्लभं यो धारयेन महेशानि न विघ्नैरभिभूयते गणेश हृदयं नाम कवचं सर्वसिद्धिदं पठेद वा पाठयेद वापि तस्य सिद्धिकरे स्थिता न प्रकाश्यं महेशानि कवचं यत्र कुत्रचित् दातव्यं भक्तियुक्ताय
गुरुदेवपराय च। नमस्तस्मै गणेशाय सर्वविघ्नविनाशिने। कार्यारम्भेषु सर्वेषु पूजितो यः सुरैरपि। पार्वती उवाच भगवन् देवदेवेश लोकानुग्रहकारकः। इदानीं श्रोत्रीमिच्छामि कवचं यत् प्रकाशितम्। एकाक्षरस्य मन्त्रस्य त्वया प्रीतेन चेतसा। वदैतद्विधिवद् देव यदि ते वल्लभास्यहम्। ईश्वर उवाच शृणु देवी प्रवक्ष्यामि नाख्ये मयपि ते ध्रुवम्। एकाक्षरस्य मन्त्रस्य कवचं सर्वकामदाम्। यस्य स्मरणमान्त्रेण न विघ्नाः प्रभवन्ति। त्रिकालम् एकालं वा ये पठन्ति सदा नराः। तेषां क्वापि भयं नास्ति संग्रामे संकटे गिरौ। भूतवेतालरक्षोभिर्ग्रहश्चापि न बाध्यते। इदं कवचं ज्ञात्वा यो जपेत गणनायकम्। न च सिद्धिमाप्नोति मूढो वर्षशतैरपि। अघोरो मे यथा मन्त्रो मन्त्राणामुत्तमोत्तमाः। तथेदं कवचं देवी दुर्लभं भुवि मानवैः। गोपनीयं प्रयत्नेन नाञ्जयेयं यस्य कस्यचित्। तव प्रीतया महेशानि कवचं कथ्येद्भुतम्। एकाक्षरस्य मन्त्रस्य गणकश्चरशरीरितः। त्रिष्टुपः छन्दस्तु विघ्नेशो देवता परिकीर्तिता। गम्भीजं शक्तिरोङ्कारः सर्वकामार्थसिद्धये। सर्वविघ्नविनाशाय विनियोगस्तु कीर्तितः। गणेशो मे शिरः पातु भालं पातु गजाननः। नेत्रे गणपतिः पातु गजकर्णः श्रुति मम। कपोलो गणनाथस्तु घ्राणं गन्धर्वपूजितः। मुखं मे सुमुखः पातु चिबुकं गिरिजासुतः। जिह्वां पातु गणक्रीडो दन्तान् रक्षतु दुर्मुखः। वाचं विनायकः पातु कष्टं पातु महोत्कटः। स्कन्धौ पातु गज स्कन्धौ बाहु मे विघ्ननाशनः। हस्तौ रक्षतु हेरम्बो वक्षः पातु महाबलः। हृदयं मे गणपति रुद्रं मे महोदरः। नाभिः गम्भीरहृदयः पृष्ठं पातु शूरप्रियः। कटिं मे विकटः पातु गुह्यं मे गुहपूजितः। उरु मे पातु कौमारं जानुनी च गणाधिपः। जङ्घे गजप्रदः पातु गुल्फौ मे धूर्जटिप्रियः। चरणौ दुर्जयः पातुर्साङ्गं गणनायकः। आमोदौ मे ग्रतः पातु प्रमोदः पातु पृष्ठतः। दक्षिणे पातु सिद्धीशो वामे विघ्नधरार्चितः। प्राच्यां रक्षतु मां नेत्यां चिन्तामणिविनायकः। आग्नेयां वक्रतुण्डो मे दक्षिणस्यामुमाशुतः। नैऋत्यां सर्वविघ्नेशः पातु नित्यं गणेश्वरः। पृथिव्यां सिद्धिदः पातु वायव्यां गजकर्णकः। कौबेर्यां सर्वसिद्धिसः ईशान्यामीशनन्दनः। ऊर्ध्वं विनायकः पातु अधो मूषकवाहनः। दिवागो क्षीरधवलः पातु नित्यं गजाननः। रात्रौ पातु गणक्रीडाः सन्धयोः सुरवन्दिताः। पाशाङ्कुशाभयकरः सर्वत्र पातु मां सदा। ग्रहभूतपिशाचेभ्यः पातु नित्यं गजाननः। स्वत्वं राजस्तमो वाचं बुद्धिं ज्ञानं स्मृतिं दयां। धर्मचतुर्विधं लक्ष्मीं लज्जां कीर्तिं कुलं वपुः। धनं धान्यं गृहं दारान् पौत्रान् सखीस्तथा। एकदन्तो वतु श्रीमान् सर्वतः शङ्करात्मजा। सिद्धिदं कीर्तिदं देवी
त्रिपठे नियतः शुचिः एककालं द्विकालं वापि भक्तिमान् न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु विद्यते सर्वपापविनिर्मुक्तो जायते भुवि मानवः यं यं कामयते नित्यं सुदुर्लभमनोरथां तं तं प्राप्नोति सकलं षड्मासानात्र संशयः मोहनस्तम्भनाकर्ष मारणो च चाटनं वशां स्मरणादेव जायन्ते नात्र कार्या विचारणा सर्वविघ्नहरं देवं गृहपीडानिवारणं सर्वशत्रुक्षयकरं सर्वापत्तिनिवारणं धृतवेदं कवचं देवी यो जपेन मन्त्रमुत्तमं न वाच्यते सविघ्नौघैः कदाचिदपि कुत्रचित् भूर्जे लिखित्वा विधिवत् धारयेद्यो नरः शुचिः एकबाहो शिरः कंठे पूजयित्वा गणाधिपाम् एकाक्षरस्य मन्त्रस्य कवचं देवी दुर्लभं यो धारयेन महेशानि न विघ्नैरभिभूयते गणेश हृदयं नाम कवचं सर्वसिद्धिदं पठेद् वा पाठयेद् वापि तस्य सिद्धिकरे स्थिता न प्रकाश्यं महेशानि कवचं यत्र कुत्रचित् दातव्यं भक्तियुक्ताय गुरुदेवपराय च नमस्तस्मै गणेशाय सर्वविघ्नविनाशिने कार्यारम्भेषु सर्वेषु पूजितो यः सुरैरपि पार्वती उवाच भगवन् देवदेवेश लोकानुग्रहकारकः इदानीं श्रोत्रीमिच्छामि कवचं यत् प्रकाशितम् एकाक्षरस्य मन्त्रस्य त्वया प्रीतेन चेतसा वदैतद्विधिवद् देव यदि ते वल्लभास्यहम् ईश्वर उवाच शृणु देवी प्रवक्ष्यामि नाख्ये मयपि ते ध्रुवम् एकाक्षरस्य मन्त्रस्य कवचं सर्वकामदां यस्य स्मरणमान्त्रेण न विघ्नाः प्रभवन्ति त्रिकालम् एकालं वा ये पठन्ति सदा नराः तेषां क्वापि भयं नास्ति संग्रामे संकटे गिरौ भूतवेतालरक्षोभिर्ग्रहश्चापि न बाध्यते इदं कवचं ज्ञात्वा यो जपेत गणनायकां न च सिद्धिमाप्नोति मूढो वर्षशतैरपि अघोरो मे यथा मन्त्रो मन्त्राणामुत्तमोत्तमाः तथेदं कवचं देवी दुर्लभं भुवि मानवैः गोपनीयं प्रयत्नेन नाञ्जयेयं यस्य कस्यचित् तव प्रीतया महेशानि कवचं कथ्येद्भुतम् एकाक्षरस्य मन्त्रस्य गणकश्चरशिरीरितः त्रिष्टुपः छन्दस्तु विघ्नेशो देवता परिकीर्तिता गम्बीजं शक्तिरोङ्कारः सर्वकामार्थसिद्धये सर्वविघ्नविनाशाय विनियोगस्तु कीर्तितः गणेशो मे शिरः पातु भालं पातु गजाननः नेत्रे गणपतिः पातु गजकर्णः श्रुति मम कपोलो गणनाथस्तु घ्राणं गन्धर्वपूजितः मुखं मे सुमुखः पातु चिबुकं गिरिजासुतः जिह्वां पातु गणक्रीडो दन्तान् रक्षतु दुर्मुखः वाचं विनायकः पातु कष्टं पातु महोत्कटः स्कन्धौ पातु गज स्कन्धौ बाहु मे विघ्ननाशनः हस्तौ रक्षतु हेरम्बो वक्षः पातु महाबलः हृदयं मे गणपति रुद्रं मे महोदरः नाभिः गम्भीरहृदयः पृष्ठं पातु शूरप्रियः कटिं मे विकटः पातु गुह्यं मे गुहपूजितः उरु मे पातु कौमारं जानुनी च गणाधिपः जङ्घे गजप्रदः पातु गुल्फौ मे धूर्जटिप्रियः चरणौ दुर्जयः पातुर्
साङ्गं गणनायकाः आमोदो मेऽग्रतः पातु प्रमोदः पातु पृष्ठतः दक्षिणे पातु सिद्धीशो वामे विघ्नधरार्चितः प्राच्याम रक्षतु मां नित्यं चिन्तामणिविनायकः आग्नेयां वक्रतुण्डो मे दक्षिणस्यामुमाशुतः नैऋत्यां सर्वविघ्नेशः पातु नित्यं गणेश्वरः पृथिव्यां सिद्धिदः पातु वायव्यां गजकर्णकः कौबेर्यां सर्वसिद्धिसः ईशान्यामीशनन्दनः ऊर्ध्वं विनायकः पातु अधो मूषकवाहनः दिवागो क्षीरधवलः पातु नित्यं गजाननः रात्रौ पातु गणक्रीडाः सन्धयोः सुरवन्दिताः पाशाङ्कुशाभयकरः सर्वत्र पातु मां सदा ग्रहभूतपिशाचेभ्यः पातु नित्यं गजाननः स्वत्वं राजस्तमो वाचं बुद्धिं ज्ञानं स्मृतिं दयां धर्मचतुर्विधं लक्ष्मीं लज्जां कीर्तिं कुलं वपुः धनं धान्यं गृहं दारान् पौत्रान् सखीस्तथा एकदन्तोऽवतु श्रीमान् सर्वतः शङ्करात्मजः सिद्धिदं कीर्तिदं देवी त्रिपठे नियतः शुचिः एककालं त्रिकालं वापि भक्तिमान् न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु विद्यते सर्वपापविनिर्मुक्तो जायते भुवि मानवः यं यं कामयते नित्यं सुदुर्लभमनोरथं तं तं प्राप्नोति सकलं षड्मासानात्र संशयः मोहनस्तम्भनाकर्ष मारणो च चाटनं वशां स्मरणादेव जायन्ते नात्र कार्या विचारणा सर्वविघ्नहरं देवं ग्रहपीडानिवारणं सर्वशत्रुक्षयकरं सर्वापत्तिनिवारणं धृतवेदं कवचं देवी यो जपेन मन्त्रमुत्तमं न वाच्यते सविघ्नौघैः कदाचिदपि कुत्रचित् भूर्जे लिखित्वा विधिवत् धारयेद्यो नरः शुचिः एकबाहो शिरः कण्ठे पूजयित्वा गणाधिपम् एकाक्षरस्य मन्त्रस्य कवचं देवि दुर्लभं यो धारयेन महेशानि न विघ्नैरभिभूयते गणेश हृदयं नाम कवचं सर्वसिद्धिदं पठेद् वा पाठयेद् वापि तस्य सिद्धिकरे स्थिता न प्रकाश्यं महेशानि कवचं यत्र कुत्रचित् दातव्यं भक्तियुक्ताय गुरुदेवपराय च नमस्तस्मै गणेशाय सर्वविघ्नविनाशिने कार्यारम्भेषु सर्वेषु पूजितो यः सुरैरपि पार्वती उवाच भगवन् देवदेवेश लोकानुग्रहकारकः इदानीं श्रोत्रीमिच्छामि कवचं यत् प्रकाशितम् एकाक्षरस्य मन्त्रस्य त्वया प्रीतेन चेतसा वदैतद्विधिवद् देव यदि ते वल्लभास्यहम् ईश्वर उवाच शृणु देवी प्रवक्ष्यामि नाख्ये मयपि ते ध्रुवम् एकाक्षरस्य मन्त्रस्य कवचं सर्वकामदां यस्य स्मरणमान्त्रेण न विघ्नाः प्रभवन्ति त्रिकालम् एकालं वा ये पठन्ति सदा नराः तेषां क्वापि भयं नास्ति संग्रामे संकटे गिरौ भूतवेतालरक्षोभिर्ग्रहश्चापि न बाध्यते इदं कवचं ज्ञात्वा यो जपेत गणनायकं न च सिद्धिमाप्नोति मूढो वर्षशतैरपि अघोरो मे यथा मन्त्रो मन्त्राणामुत्तमोत्तमाः तथेदं कवचं देवी दुर्लभं भुवि मानवैः गोपनीयं प्रयत्नेन नाञ्जयेयं यस्य कस्यचित् तव प्रीतया महेशानि
कवचं कथ्येद्भुताम् एकाक्षरस्य मन्त्रस्य गणकश्चरशरीरितः त्रिष्टुपः छन्दस्तु विघ्नेशो देवता परिकीर्तिता गम्भीजं शक्तिरोङ्कारः सर्वकामार्थसिद्धये सर्वविघ्नविनाशाय विनियोगस्तु कीर्तितः गणेशो मे शिरः पातु भालं पातु गजाननः नेत्रे गणपतिः पातु गजकर्णः श्रुति मम कपोलो गणनाथस्तु घ्राणं गन्धर्वपूजितः मुखं मे सुमुखः पातु चिबुकं गिरिजासुतः जिह्वां पातु गणक्रीडो दन्तान् रक्षतु दुर्मुखः वाचं विनायकः पातु कष्टं पातु महोत्कटः स्कन्धौ पातु गज स्कन्धौ बाहु मे विघ्ननाशनः हस्तौ रक्षतु हेरम्बो वक्षः पातु महाबलः हृदयं मे गणपति रुद्रं मे महोदरः नाभिः गम्भीरहृदयः पृष्ठं पातु शूरप्रियः कटिं मे विकटः पातु गुह्यं मे गुहपूजितः उरु मे पातु कौमारं जानुनी च गणाधिपः जङ्घे गजप्रदः पातु गुल्फौ मे धूर्जटिप्रियः चरणौ दुर्जयः पातुर्साङ्गं गणनायकः आमोदौ मे ग्रतः पातु प्रमोदः पातु पृष्ठतः दक्षिणे पातु सिद्धीशो वामे विघ्नधरार्चितः प्राच्यां रक्षतु मां नेत्यां चिन्तामणि विनायकः आग्नेयां वक्रतुण्डो मे दक्षिणस्यामुमाशुतः नैऋत्यां सर्वविघ्नेशः पातु नित्यं गणेश्वरः पृथिव्यां सिद्धिदः पातु वायव्यां गजकर्णकः कौबेर्यां सर्वसिद्धिसः ईशान्यामीशनन्दनः ऊर्ध्वं विनायकः पातु अधो मूषकवाहनः दिवागो क्षीरधवलः पातु नित्यं गजाननः रात्रौ पातु गणक्रीडाः सन्धयोः सुरवन्दिताः पाशाङ्कुशाभयकरः सर्वत्र पातु मां सदा ग्रहभूतपिशाचेभ्यः पातु नित्यं गजाननः स्वत्वं राजस्तमो वाचं बुद्धिं ज्ञानं स्मृतिं दयां धर्मचतुर्विधं लक्ष्मीं लज्जां कीर्तिं कुलं वपुः धनं धान्यं गृहं दारान् पौत्रान् सखीस्तथा एकदन्तो वतु श्रीमान् सर्वतः शङ्करात्मजः सिद्धिदं कीर्तिदं देवी त्रिपठे नियतः शुचिः एककालं द्विकालं वापि भक्तिमान् न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु विद्यते सर्वपापविनिर्मुक्तो जायते भुवि मानवः यं यं कामयते नित्यं सुदुर्लभमनोरथां तं तं प्राप्नोति सकलं षड्मासानात्र संशयः मोहनस्तम्भनाकर्ष मारणो च चाटनं वशां स्मरणादेव जायन्ते नात्र कार्या विचारणा सर्वविघ्नहरं देवं गृहपीडानिवारणं सर्वशत्रुक्षयकरं सर्वापत्तिनिवारणं धृतवेदं कवचं देवी यो जपेन मन्त्रमुत्तमं न वाच्यते सविघ्नौघैः कदाचिदपि कुत्रचित् भूर्जे लिखित्वा विधिवत् धारयेद्यो नरः शुचिः एकबाहो शिरः कण्ठे पूजयित्वा गणाधिपम् एकाक्षरस्य मन्त्रस्य कवचं देवि दुर्लभं यो धारयेन महेशानि न विघ्नैरभिभूयते गणेश हृदयं नाम कवचं सर्वसिद्धिदम् पठेद वा पाठयेद वापि तस्य सिद्धिकरे स्थिता न प्रकाश्यं महेशानि कवचं यत्र कुत्रचित् दातव्यं भक्तियुक्ताय गुरुदेवपराय च।